पङ्कजधारिणी मणिलसत्ताटङ्ककर्णोज्ज्वला दक्षीलम्बकरा किरीटमकुटा तुङ्गस्तनोर्कञ्जुका अन्योन्यक्षणसंयुता शरवणोद्भूतस्य पार्श्वे स्थिता गुञ्जामाल्यधरां प्रबालवसनां वल्लीश्वरीं भावये। पीतामुत्पलधारिणीं सचिसुतां पीताम्बरालङ्कृता वामेलम्बकरां महेन्द्रतनयां मन्दारमालाधरा देवैरर्चितपादपद्मयुगलां स्कन्दस्य वामे स्थिता सेनां दिव्यविभूषितां त्रिनयनां देवीं त्रिभङ्गीं भजे। श्यामां पङ्कजधारिणी मणिलसत्ताटङ्ककर्णोज्ज्वला दक्षीलम्बकरा किरीटमकुटा तुङ्गस्तनोर्कञ्जुका अन्योन्यक्षणसंयुता शरवणोद्भूतस्य पार्श्वे स्थिता गुञ्जामाल्यधरां प्रबालवसनां वल्लीश्वरीं भावये। पीतामुत्पलधारिणीं सचिसुतां पीताम्बरालङ्कृता वामेलम्बकरां महेन्द्रतनयां मन्दारमालाधरा देवैरर्चितपादपद्मयुगलां स्कन्दस्य वामे स्थिता सेनां दिव्यविभूषितां त्रिनयनां देवीं त्रिभङ्गीं भजे। श्यामां पङ्कजधारिणी मणिलसत्ताटङ्ककर्णोज्ज्वला दक्षीलम्बकरा किरीटमकुटा तुङ्गस्तनोर्कञ्जुका अन्योन्यक्षणसंयुता शरवणोद्भूतस्य पार्श्वे स्थिता गुञ्जामाल्यधरां प्रबालवसनां वल्लीश्वरीं भावये। पीतामुत्पलधारिणीं सचिसुतां पीताम्बरालङ्कृता वामेलम्बकरां महेन्द्रतनयां मन्दारमालाधरा देवैरर्चितपादपद्मयुगलां स्कन्दस्य वामे स्थिता सेनां दिव्यविभूषितां त्रिनयनां देवीं त्रिभङ्गीं भजे। श्यामां पङ्कजधारिणी मणिलसत्ताटङ्ककर्णोज्ज्वला दक्षीलम्बकरा किरीटमकुटा तुङ्गस्तनोर्कञ्जुका अन्योन्यक्षणसंयुता शरवणोद्भूतस्य पार्श्वे स्थिता गुञ्जामाल्यधरां प्रबालवसनां वल्लीश्वरीं भावये। पीतामुत्पलधारिणीं सचिसुतां
पीताम्बरालङ्कृतां वामे लम्बकरां महेन्द्रतनयां मन्दारमालाधरां देवैरर्चितपादपद्मयुगलां स्कन्दस्य वामे स्थितां सेनां दिव्यविभूषितां त्रिनयनां देवीं त्रिभङ्गीं भजे। श्यामां पङ्कजधारिणी मणिलसत्ताटङ्ककर्णोज्ज्वलां दक्षीलम्बकरां किरीटमकुटा तुङ्गस्तनोर्कञ्जुकाम् अन्योन्यक्षणसंयुतां शरवणोद्भूतस्य पार्श्वे स्थितां गुञ्जामाल्यधरां प्रबालवसनां वल्लीश्वरीं भावये। पीतामुत्पलधारिणीं सचिसुतां पीताम्बरालङ्कृतां वामे लम्बकरां महेन्द्रतनयां मन्दारमालाधरां देवैरर्चितपादपद्मयुगलां स्कन्दस्य वामे स्थितां सेनां दिव्यविभूषितां त्रिनयनां देवीं त्रिभङ्गीं भजे। श्यामां पङ्कजधारिणी मणिलसत्ताटङ्ककर्णोज्ज्वलां दक्षीलम्बकरां किरीटमकुटा तुङ्गस्तनोर्कञ्जुकाम् अन्योन्यक्षणसंयुतां शरवणोद्भूतस्य पार्श्वे स्थितां गुञ्जामाल्यधरां प्रबालवसनां वल्लीश्वरीं भावये। पीतामुत्पलधारिणीं सचिसुतां पीताम्बरालङ्कृतां वामे लम्बकरां महेन्द्रतनयां मन्दारमालाधरां देवैरर्चितपादपद्मयुगलां स्कन्दस्य वामे स्थितां सेनां दिव्यविभूषितां त्रिनयनां देवीं त्रिभङ्गीं भजे। श्यामां पङ्कजधारिणी मणिलसत्ताटङ्ककर्णोज्ज्वलां दक्षीलम्बकरां किरीटमकुटा तुङ्गस्तनोर्कञ्जुकाम् अन्योन्यक्षणसंयुतां शरवणोद्भूतस्य पार्श्वे स्थितां गुञ्जामाल्यधरां प्रबालवसनां वल्लीश्वरीं भावये। पीतामुत्पलधारिणीं सचिसुतां पीताम्बरालङ्कृतां वामे लम्बकरां महेन्द्रतनयां मन्दारमालाधरां देवैरर्चितपादपद्मयुगलां स्कन्दस्य वामे स्थितां सेनां दिव्यविभूषितां त्रिनयनां देवीं त्रिभङ्गीं भजे। श्यामां
पङ्कजधारिणी मणिलसत्ताटङ्ककर्णोज्ज्वला दक्षीलम्बकरा किरीटमकुटा तुङ्गस्तनोर्कञ्जुका अन्योन्यक्षणसंयुता शरवणोद्भूतस्य पार्श्वे स्थिता गुञ्जामाल्यधरां प्रबालवसनां वल्लीश्वरीं भावये पीतामुत्पलधारिणीं सचिसुतां पीताम्बरालङ्कृता वामेलम्बकरां महेन्द्रतनयां मन्दारमालाधरा देवैरर्चितपादपद्मयुगलां स्कन्दस्य वामे स्थिता सेनां दिव्यविभूषितां त्रिनयनां देवीं त्रिभङ्गीं भजे श्यामां पङ्कजधारिणी मणिलसत्ताटङ्ककर्णोज्ज्वला दक्षीलम्बकरा किरीटमकुटा तुङ्गस्तनोर्कञ्जुका अन्योन्यक्षणसंयुता शरवणोद्भूतस्य पार्श्वे स्थिता गुञ्जामाल्यधरां प्रबालवसनां वल्लीश्वरीं भावये पीतामुत्पलधारिणीं सचिसुतां पीताम्बरालङ्कृता वामेलम्बकरां महेन्द्रतनयां मन्दारमालाधरा देवैरर्चितपादपद्मयुगलां स्कन्दस्य वामे स्थिता सेनां दिव्यविभूषितां त्रिनयनां देवीं त्रिभङ्गीं भजे श्यामां पङ्कजधारिणी मणिलसत्ताटङ्ककर्णोज्ज्वला दक्षीलम्बकरा किरीटमकुटा तुङ्गस्तनोर्कञ्जुका अन्योन्यक्षणसंयुता शरवणोद्भूतस्य पार्श्वे स्थिता गुञ्जामाल्यधरां प्रबालवसनां वल्लीश्वरीं भावये पीतामुत्पलधारिणीं सचिसुतां पीताम्बरालङ्कृता वामेलम्बकरां महेन्द्रतनयां मन्दारमालाधरा देवैरर्चितपादपद्मयुगलां स्कन्दस्य वामे स्थिता सेनां दिव्यविभूषितां त्रिनयनां देवीं त्रिभङ्गीं भजे श्यामां पङ्कजधारिणी मणिलसत्ताटङ्ककर्णोज्ज्वला दक्षीलम्बकरा किरीटमकुटा तुङ्गस्तनोर्कञ्जुका अन्योन्यक्षणसंयुता शरवणोद्भूतस्य पार्श्वे स्थिता गुञ्जामाल्यधरां प्रबालवसनां वल्लीश्वरीं भावये पीतामुत्पलधारिणीं सचिसुतां
पीताम्बरालङ्कृतां वामे लम्बकरां महेन्द्रतनयां मन्दारमालाधरां देवैरर्चितपादपद्मयुगलां स्कन्दस्य वामे स्थितां सेनां दिव्यविभूषितां त्रिनयनां देवीं त्रिभङ्गीं भजे। श्यामां पङ्कजधारिणी मणिलसत्ताटङ्ककर्णोज्ज्वला दक्षीलम्बकरा किरीटमकुटा तुङ्गस्तनोर्कञ्जुका अन्योन्यक्षणसंयुतां शरवणोद्भूतस्य पार्श्वे स्थितां गुञ्जामाल्यधरां प्रबालवसनां वल्लीश्वरीं भावये। पीतामुत्पलधारिणीं सचिसुतां पीताम्बरालङ्कृतां वामे लम्बकरां महेन्द्रतनयां मन्दारमालाधरां देवैरर्चितपादपद्मयुगलां स्कन्दस्य वामे स्थितां सेनां दिव्यविभूषितां त्रिनयनां देवीं त्रिभङ्गीं भजे। श्यामां पङ्कजधारिणी मणिलसत्ताटङ्ककर्णोज्ज्वला दक्षीलम्बकरा किरीटमकुटा तुङ्गस्तनोर्कञ्जुका अन्योन्यक्षणसंयुतां शरवणोद्भूतस्य पार्श्वे स्थितां गुञ्जामाल्यधरां प्रबालवसनां वल्लीश्वरीं भावये। पीतामुत्पलधारिणीं सचिसुतां पीताम्बरालङ्कृतां वामे लम्बकरां महेन्द्रतनयां मन्दारमालाधरां देवैरर्चितपादपद्मयुगलां स्कन्दस्य वामे स्थितां सेनां दिव्यविभूषितां त्रिनयनां देवीं त्रिभङ्गीं भजे। श्यामां पङ्कजधारिणी मणिलसत्ताटङ्ककर्णोज्ज्वला दक्षीलम्बकरा किरीटमकुटा तुङ्गस्तनोर्कञ्जुका अन्योन्यक्षणसंयुतां शरवणोद्भूतस्य पार्श्वे स्थितां गुञ्जामाल्यधरां प्रबालवसनां वल्लीश्वरीं भावये। पीतामुत्पलधारिणीं सचिसुतां पीताम्बरालङ्कृतां वामे लम्बकरां महेन्द्रतनयां मन्दारमालाधरां देवैरर्चितपादपद्मयुगलां स्कन्दस्य वामे स्थितां सेनां दिव्यविभूषितां त्रिनयनां देवीं त्रिभङ्गीं भजे।